शिवाय वंदे शंभुमुमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे वंदे भक्त जनाश्रयं च वरदं वंदे शिवं शंकरं वंदे भक्त जनाश्रयं च वरदं वंदे शिवं प्रयतो भूत्वा ममता युधिष्ठिरा प्राञ्जलिः प्राप विप्रशि नाम संग्रहमादितः प्राञ्जलिः प्राप विप्रशि नाम संग्रहमादितः उपमन्यु उवाच ब्रह्म प्रोक्तैः ऋषि प्रोक्तैः वेद वेदांग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तंडिना भक्त्या कृतैर्वेद कृतात्मना यथोक्तैः साधुभिख्यातैः मुनिभिस्तत्त्वदर्शिभिः प्रवदं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम् यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयेनं भवं देवं भक्तस्त्वं परमेश्वरम् तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनम् न शक्यं विस्तरात् कृत्स्नम् वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतिनामपि वर्षशतैरपि यस्यादिमध्यमां तानि गम्यं तेन सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् कार्क्येन माधव किं तु देवस्य महतः संक्षिप्ताद्पदाक्षरम् शक्तितश्चरितं पक्षे प्रसादात्तस्य धीमतः अप्राप्य तु ततो नुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यसुज्ञातस्तुतो वै स तदा
अद्योने महात्मनः नाम्ना किं किस्समुद्देश्यं वक्षामव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः नाम्ना किं किस्समुद्देश्यं विश्वरूपस्य धीमतः शृणु नाम्ना जयं कृष्ण यदुक्तं पद्मयोनिना दशनामसहस्राणि यान्याः प्रपितामहः तानि निर्मध्यमनसा दध्नो घृतमिवो धृतम् गिरे सारं यथा हेम पुष्पसारं यथा मधु घृतासारं यथा मन्दः तदैतत्सारमद्भुतम् सर्वपापापहमिदं चतुर्वेदसमन्वितम् रक्षोघ्नं पावनं महत् इदं भक्त्याय दातव्यं श्रद्धया नास्तिकाय च नाश्रद्धदानरूपाय नास्तिकाय जितात्मने यश्चाभ्यसूयते देवं कारणात् सह पूर्वै सहात्मजैः इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम् यं ज्ञात्वात्यन्तकालेऽपि गच्छेत् परमां गतिम् पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्राप्य तेन तण्डीकृतो भवेत् स्वर्गाच्चैवात्र भूलोकम् तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम् शान्तानामपि यस्यान्तो द्युतीनामपि यद्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देव ऋषीणा
योगी योज्यो महाबीजो
सुवर्णरेता सर्वज्ञा सुबीजाबीजवानः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपस्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्दिग्वासाः कामयेव च मन्त्रविः परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धम्मी बाणहस्तः कपालवान् असनी सदग्नि खड्गी पट्टसीजायु धीमः स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः मुष्णीषी च सुभद्रश्च बुधग्रो विनतस्तदा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपर्ध्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्गो ऊर्ध्वसायी नभस्थलः त्रिजटी क्षीरवासाश्च रुद्रसेनापतिर्विभुः अहश्च नो नक्तं चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः कालयोगी महानादः सर्वकामश्च दुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पानो नित्यो निहो निरालयः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अधर्षणो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितो ध्वो जितो मरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यद्रोधरूपो न्यद्रोधः वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महासनः विश्वक्सेनो हरिर्यज्ञः संयुगपीडवाहनः तीक्ष्णतापश्च हर्यस्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञसमुद्रो बडबामुखः हुतासनसहायश्च प्रशान्तात्मा हुतासनः बुग्रतेजा महातेजा जन्यो विजयद्वादवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाल
मूर्तिजो मूर्त गोबली वैणवी पननीताणि खली काल कटं कटः नक्षत्र विग्रह मति गुणबुद्धि प्रजापतिर्विश्वबाहुर्विभाजस्सर्वतोमुखः विमोचनस्तु शरणो हिरण्यकवचोद्भवः मृणयो बलचारी च पहिचारी श्रुतस्तदा सर्वतोर्यनिनादी च सर्वतोज्ञपरिग्रहः व्याणरूपो गुहामासी ग्रहमालीतरङ्गवित् त्रिदशः कालदृक्कर्मा सर्वबन्धविमोचनः बन्धनस्य सुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वसाधु निषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववासो सर्वचारी दुर्वासा वासवो मनः हैवो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो विजयाक्षो विशारदः संग्रहो निग्रहः कर्ता सर्वचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपदृक् सर्वकामप्रदश्चैव सर्वदः सर्वतो मुखः आकाशनिर्विरूपश्च निपातो ह्यवसः खगः रौद्ररूपोऽंसुरादित्यो बहुरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियवासी उपदेशकरो करः मुनिरात्मा निरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः सिद्धयोगी महर्षिश्च सिद्धार्थ सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्ठीभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमुस्तम्भन एव च वृत्तावृत्तकरस्ताला मधुर्मधुगलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रित पूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो
चतुर्मुखो महालिङ्गः चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता आध्यात्मानुगतो बलः इतिहासः सङ्कल्पश्च गौतमो धनिजागरः दम्भो ह्यदम्भो वैदम्भो वस्यो वसकरः कलिः लोककर्ता पशुपतिः महाकर्ता ह्यनौषधः अक्षरम् परमं ब्रह्मा बलवान् चक्रयेव च नीतिर्य नीति शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो धत्व मित्रजित् मन्त्रकारो विद्वांसमरमर्दनः महामेघनिवासी च महाघोरो वसीकरः अग्निज्वालो महाज्वालो ह्यतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तदाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्तिभावश्च भागी भागकरो लघुः पुस्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तपो महाकर्णो महाष्टश्च महाहनुः महानाशो महाकम्भुर्महाग्रीव श्मशानभाक् महावक्ष महोरस्तो ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्टश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वा महामुखः महानभो महारोम महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः दण्डली मेरुधामा च देवाधिपतिरेव च अधर्वशेषः सामान्य ऋक्सहस्रामिदेक्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तदा अमोघार्धः प्रसादश्च अभिगम्य सुदस्य नः उपकारः प्रियः सर्वः कनकः काञ्चनक्षभिः नाभिर्नन्दिकरो भावः पुष्करः स्तपति स्थिरः द्वादशस्त्रासनः
यज्ञो यज्ञ समाहितः नत्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परो परः गन्धर्वो यदिति स्ताक्षात् सुविज्ञेयः सुशारदः परस्वधायुधो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञकारिः स कामारिः महादंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोदनः अमरेश महादेव विश्वदेवः सुरारिः अहिर्भुज्यो निलाभश्च चेकितानो कविस्तथा अजैकपाच्यकापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः कन्दो वैश्रवणास्तदा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुः यमा सविता रविः उशम्भुश्च विधाता च मां धाता भूतभावनः विभुर्वन्न विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भः चन्द्रवक्त्रोऽनिलो नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचं च कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेव सुखासक्तः सदसत् सर्वरत्नविदे कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः सारग्रीवो महाजक्रुरलोलश्च महौषधः सिद्धार्थकारि सिद्धार्थः छन्दो व्याकरणोत्तरः सिंहनादस्य
सिंहदष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जलत्कालः कालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपति अहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतोऽप्यस्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः शत्रुतश्च युगाधिपः गोपाली गोपतिर्ग्रामो गोचर्म वसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशकः प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपः सक्तो रतिर्नरः महागीतो महामृत्यो अप्सरोगणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चरः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परधीपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्यात्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिविषु पर्वणा आषाढश्च सुषाढश्च ध्रुवोधहरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापदः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च हृदयोगी च सर्वयोगी महाबलः समाम्नाय समाम्नायः तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्ताङ्गो महार्णवनिपानविते मूलं विशालोह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोऽधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागः नो वधः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमानो महामानः शशिहरिसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिनेत्रश्च विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुध सहः निवेदनः सुखा जातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणा
मंधानो बहुलो वायुः सकलसर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहरणो महान् क्षत्रं सुक्षत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुं मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्मात्मा शतघ्नी पाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपदैकात्मा तिग्मतेज स्वयं भुवः ऊर्ध्वगात्मा पशुपतिः अन्तरात्मा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहास्रग्वी नीलमौळिः पिनाकभृते उमापते उमाकान्तो जाह्नवी ध्रुदुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः जत्रुः श्वेतपिङ्गळः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृते सर्वपार्श्वमुखस्त्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिः वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गः सुसङ्क्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः सङ्ख्या समापनः कला काष्ठालवामात्रा मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यः सुनिर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणम् आह्लादनं चैव ब्रह्मलोकः परा गतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः
सर्वदेवमयोचिं च देवतात्मात्मसंभवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजो मरः वीड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो ग्रवरसूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तस्थोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कांतो निजः सर्गः पवित्रं सर्वपावनः श्रृङ्गी श्रृङ्गप्रियो बभ्रुराजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्मा भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् इति उत्तरपीठिका यथा प्रधानं भगवान् इति भक्त्या स्तुतो मया यं न ब्रह्मादयो देवा विदुस्तत्त्वेन नश्यः स्तोतम्यमर्च्यं वन्द्यं च तत्प्रोष्यति जगत्पतितं भक्त्यात्मेवं पुरस्कृत्य मयो यज्ञपतिर्विभुः ततोऽभ्यनुज्ञा सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना एतदि परमं ब्रह्मपरं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः स्तूयमानो महादेवः स्तुत्यते नियतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तदैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिका श्रद्धधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्यमीशानां परं देवं सनातनम् कर्मणा मनसा वाचा भावेनामिततेजसः शयानाजाग्रमाणश्च प्रजन्नुपविशस्तदा उन्मिषन्निमिषश्चैव चिन्तयन्तः पुनः पुनः शृण्वतः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तस्तूयामानश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिः
ananya sarva bhavatah bhavinah karanam chasya sarva muktasya sarvada yetad deveshu dushprapam manushyeshu nalabhyate nirvighna nirmala भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते येन यान्ति परां सिद्धिं तद्भावगतचेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रपन्नवश्च नो देवः संसारात् तां समुद्धरेत् एवमन्ये विकुर्वन्ति देवाः संसारमोचनम् मनुष्याणां हृदे देवं नान्याशक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासास्तुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयात् गीयते च स बुद्धेत ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत् पठन्ति एकभक्त्या तु शङ्करे गतिं तथा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्जमेकं चरेद्भक्तः प्राप्नुयादीक्षितं फलम् एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्त्राय शक्त्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तं विभागमत् महता तपसा प्राप्तं तण्डिना ब्रह्मसद्मने तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् अहवैवस्वतो यमः मार्कण्डेयाय वार्षेय नाचिकेतोऽभ्यभाषतः मार्कण्डेयान् मया प्राप्तो नियमेन जनार्दनः तवाप्यहममित्रघ्नस्तवं दद्याङ्क्यविश्रुतम् धन्यं वीरेण सम्मितम् न्यासविघ्नं विकुर्वन्ति दानवा यक्ष राक्षसाः पिशाचाया तु धानवा गुह्यका भुजगापि यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः
अभग्नयोगो वर्ष्यन्तु सो स्वमेध फलं लभेत अभग्नयोगो वर्ष्यन्तु सो स्वमेध फलं लभेत सो स्वमेध फलं लभेत।